नमः इदं दुर्वात्मम् ओम श्री लक्ष्मी तानि गणपुर दोटी कामनादि देवता ओम श्री लक्ष्मी नमः श्री लक्ष्मी नमः एक पुष्पांजलि ओम श्री लक्ष्मी नमः ओम भूर्भुवस्सुः श्री सरस्वती आगच्छत यतिष्ठत तानि पाठागातुं सरस्वती नमः इदं लेखनं श्री सरस्वती नमः इदं सिन्दूराभरणं श्री सरस्वती नमः इदं क्षतम् ओम श्री सरस्वती नमः एतानि पुष्पाणि ओम श्री सरस्वत्यै नमः इदं तुलवादम् ओम श्री सरस्वती नमः इदं समीपत्रम् ओम श्री सरस्वत्यै नमः एतानि गणपुर धूपदीप्ताम्बूलनाभि नैवेद्यानि ओम श्री सरस्वती नमः सरस्वती नमः एक पुष्पांजलि ओम श्री सरस्वती नमः ओम भूर्भुवस्सुः श्री दक्षिणकालकाय आगच्छत यतिष्ठत तानि पाठान् दक्षिणकालकाभ्यां नमः इदं लेपनं श्री दक्षिणकालकाभ्यां नमः इदं सिन्दूराभरणं श्री दक्षिणकालकाभ्यां नमः इदं क्षतं श्री दक्षिणकालकाभ्यां नमः एतानि पुष्पाणि ओम श्री दक्षिणकालकाभ्यां नमः इदं तुलवादनम् ओम श्री दक्षिणकालकाभ्यां नमः इदं समीपत्रम् ओम श्री दक्षिणकालकाभ्यां नमः एतानि गणपुर धूपदीप्ताम्बूलनाभि दक्षिणकालकाभ्यां नमः एक पुष्पांजलि ओम श्री दक्षिणकालकाभ्यां नमः ओम भूर्भुवस्सुः श्री गौरी शंकरो याचतं यतिष्ठतं एतानि पाठान् नमः इदं लेपनं श्री गौरी शंकराभ्यां नमः इदं सिन्दूराभरणं श्री गौर्यै नमः इदं क्षतं श्री गौरी शंकराभ्यां नमः एतानि पुष्पाणि ओम श्री गौरी शंकराभ्यां नमः इदं तुलवादनम् ओम श्री गौरी शंकराभ्यां नमः इदं समीपत्रं श्री गौरी शंकराभ्यां नमः तानि गणपुर धूपदीप्ताम्बूलनाभि नमः एक पुष्पांजलि ओम श्री गौरी शंकराभ्यां नमः भूर्भुवस्सुः श्री वीरमणि आगच्छत यतिष्ठत तानि पाठान् श्री वीरवते नमः इदं लेपनं श्री वीरवते नमः इदं सिन्दूराभरणं श्री वीरवते नमः इदं क्षतम् ओम श्री